दशमस्कन्धः अथ षट्पञ्चाशत्तमोऽध्यायः 56th chapter श्लोका 1 श्रीशुक उवाच पुत्रादितस्वतनयां कृष्णाय कृतकिल्बिषः येन मणिना स्वयमुद्यम्य दत्तवान् राजोवाच किमकरोत् ब्रह्मन् कृष्णस्य किल्बिषम् कुतस्तस्य कस्मादत्ता सुताहरेः उवाच तत्राजिदस्सु भक्तस्य परमः सखा तस्मै मणिं प्रादात् सूर्यस्तुष्टस्य मन्तकम् ब्रह्मणिं कंठे ब्राजमानो यथा रविः द्वारकां राजं तेजसा नौपलक्षितः वीर्यते अक्षैर्भगवते शशंसुः सूर्यशङ्किताः तं विलोक्य जना दूरात् तेजसा मृष्टदृष्टयः वीर्यन्ते अक्षैर्भगवते शशंसुः सूर्यशङ्किताः नारायण नमस्तेस्तु शङ्खचक्र गदाधर दामोदरारविन्दाक्ष गोविन्दाय गुणन्दना दामोदरारविन्दाक्ष
याति सविता त्वां दिदिक्षुः जगत्पते गभस्ति चक्रेण नृणां चक्षुषि दिग्मगुः विच्छन्ति ते मार्गं त्रिलोक्यां विबुधर्षभाः ज्ञात्वाद्यगूढं यदुषु द्रष्टुं त्वां यात्यजः प्रभो उवाच निशम्य बालवचनं प्रहस्याम्बुजलोचनः मोहनासुरविर्देवः सत्राजिन्मणिना ज्वलन् स्वगृहं श्रीमते कृतकौतुकमङ्गलम् देव सदने मणिं विप्रैर्यवेशयत् दिने स्वर्णभारानष्टौ ससृजति प्रभो क्षमार्यरिष्टानि सर्पादिव्याधयो शुभाः मायुनस्तत्र यत्रास्ते अभ्यर्चितो मनिः याचितो मणिं क्वापि यदुराजाय शौरिणा मूढोक्तकामुकः प्रादाद्याज्ञाभङ्गमतर्कयन् कदा मणिं कंठे प्रतिमुच्य हता प्रभं महाप्रभम् मोहयमारुह्य मृगयां व्यचरद्वने
सहयं हत्वा मणिमाच्छिद्य केसरी रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी गिरिं निगतो मणिमिच्छता गिरिं विसञ्जाम्बवता निगतो मणिमिच्छता गिरिं विसञ्जाम्बवता निगतो मणिमिच्छता रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी गिरिं विसञ्जाम्बवता निगतो मणिमिच्छता चक्रे कुमारस्य मणिं क्रीडनकं विले चक्रे कुमारस्य मणिं क्रीडनकं विले चक्रे कुमारस्य मणिं क्रीडनकं विले भ्रातरं भ्राता सत्राजित् पर्यतप्यत अपश्यन् भ्रातरं भ्राता सत्राजित् पर्यतप्यत अपश्यन् भ्रातरं भ्राता सत्राजित् पर्यतप्यत सोऽपि चक्रे कुमारस्य मणिं क्रीडनकं विले अपश्यन् भ्रातरं भ्राता सत्राजित् पर्यतप्यत कृष्णेन निगतो मणिग्रीवो वनं गतः कृष्णेन निहतो मणिग्रीवो वनं गतः कृष्णेन निहतो मणिग्रीवो वनं गतः राममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः राममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः राममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः प्रायकृष्णेन निहतो मणिग्रीवो वनं गतः राममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः भगवान् तदुपश्रुत्य दुर्यशो लिप्तमात्मनि भगवान् तदुपश्रुत्य दुर्यशो लिप्तमात्मनि भगवान् तदुपश्रुत्य दुर्यशो लिप्तमात्मनि मार्तुं प्रसेन पदवी मण्डपत्यत नागरैः मार्तुं प्रसेन पदवी मण्डपत्यत नागरैः मार्तुं प्रसेन पदवी मण्डपत्यत नागरैः भगवान् तदुपश्रुत्य दुर्यशो लिप्तमात्मनि मार्तुं प्रसेन पदवी मण्डपत्यत नागरैः प्रसेनमश्वं च वीक्ष्य केसरिना वने प्रसेनमश्वं च वीक्ष्य केसरिणा वने प्रसेनमश्वं च वीक्ष्य केसरिणा वने पञ्चाद्रिपृष्ठे निगतं ऋक्षेण ददृशुर्जनाः तं चाद्रिपृष्ठे निहतं ऋक्षेण ददृशुर्जनाः तं चाद्रिपृष्ठे निहतं ऋक्षेण ददृशुर्जनाः हतं प्रसेनमश्वं च वीक्ष्य केसरिणा वने तं चाद्रिपृष्ठे निहतं ऋक्षेण ददृशुर्जनाः राजबिलं भीमम् अन्धेन तमसावृतम् राजबिलं भीमम् अन्धेन तमसावृतम् राजबिलं भीमम् अन्धेन तमसावृतम् एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः राजबिलं भीमम् अन्धेन तमसावृतम् एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतम् मणिश्रेष्ठं बालक्रीडनकं कृतम् तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतम् हर्तुं कृतमतिस्तस्मिन् अवतस्तेऽर्भकान्तिके हर्तुं कृतमतिस्तस्मिन् अवतस्तेऽर्भकान्तिके हर्तुं कृतमतिस्तस्मिन् अवतस्तेऽर्भकान्तिके तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतम् हर्तुं कृतमतिस्तस्मिन् अवतस्तेऽर्भकान्तिके सा पूर्वं नरं दृष्ट्वा धात्री चुक्रोश भीतवत् पूर्वं नरं दृष्ट्वा धात्री चुक्रोश भीतवत् पूर्वं नरं दृष्ट्वा धात्री चुक्रोश भीतवत् कृत्वाभ्यद्रवत् क्रुद्धः जाम्बवान् बलिनाम्बरः क्रुद्धः जाम्बवान् बलिनाम्बरः तच्छ्रुत्वा
तेन युयुधे स्वामिनात्मनः वे भगवता तेन युयुधे स्वामिनात्मनः वे भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृत कुपितो नानुभाववित् पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् सर्वे भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द